अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां एकादश स्कंदे एकादशो अध्याय प्रारंभ। श्री भगवान वाच बद्धो मुक्तो इति व्याख्या गुणतमेन वस्तुतः गुणस्य माया मूलत्वात् न मे मोक्षो न बंधनम् शोको मोहासुखं दुःखं देहापत्तिश्च मायया सपनो यथात्मनो ख्याति संसतिर्न तु वास्तवी विद्या विद्ये विद्या अविद्ये मम तनु विद्धि उद्धवो शरीरीणां मोक्षो बन्धकरि आद्ये मायया मे विनिर्मिते एकस्वैव ममांशस्य जीवस्वैव महामते बद्धो अशा विद्याया अनादिर विद्याया च तथेतर एकस्वैव ममांसस्य जीवस्वैव महामते बद्धो अशा विद्याया अनादिर विद्याया च तथेतर अथो बद्धस्य मुक्तस्य वैलक्षण्यं वदामिते विरुद्धो धर्मिनो स्थातो स्थितयोरेको धर्मीणि सुपर्णो वेतौ सदृशौ सखायौ यदृच्छयैतौ कृतो निडौ च विख्ये एकहस्तयो खादति पिप्पल्यान्यां मन्नो निरन्ययोपि बलेनो भूयान् आत्मानम् अन्नं च स वेदो विद्यान् अपिप्पल्यानादो न तु पिप्पलादः आत्मानम् अन्नं च स वेदो विद्यान् अपि पलादो न तु पिप्पलादः जो अविद्यया युक् स तु नित्यबद्धो विद्यामयो यः स तु नित्यमुक्तः देहस्थयोऽपि न देहस्थो विद्वान् स्वप्नाद् यथोत्थितः अदेहस्थयोऽपि देहस्थो कुमतिः स्वप्नोद्रिक् यथा इन्द्रियैरिन्द्रियार्थेषु गुणैरपि गुणेषु च गृह्यमानेषु अहं कुर्यात् न विद्यानो यस्तु अभिक्रियं दैवाधीने शरीरे अस्मिन् गुणोभाव्येन कर्मणा वर्तमानो अबुधस्तत्र कर्तास्मि इति निबध्यते एवं विरक्तः शयनो आसनाटनो मज्जने दर्शनो स्पर्शनो घ्राणो भजनो श्रवणादिषु न तथा विद्धते विद्यान् तत्रो तत्रादयन् गुणान् प्रकृतिस्थयोऽपि असंशक्तो यथाखं स वितानीलः वैशारदीयक्षया वैशारदीयक्षया असङ्गोऽसीतयाश्छिन्न संशयो प्रतिबुद्धो इव स्वप्नानो नानात्वात् विनिवर्तते यशोऽशोर्वीतसङ्कल्पः प्राणेन्द्रियो मनोधियां वृत्तयोः स विनिर्मुक्तो देहस्थोऽपि हि तद्गुणै यस्यात्मा हिंसति हिंसैर्जेनो किञ्चिद् यदृच्छया यस्यात्मा हिंसति यस्यात्मा हिंसति हिंसैर्जेनो किञ्चिद् यदृच्छया यस्यात्मा हिंसते यस्यात्मा हिंसते
हिंस्रैर् हिंस्रैर् जस्यात्मा हिंस्रति जस्यात्मा हिंस्रति जस्यात्मा हिंस्यति जस्यात्मा हिंस्यति हिंस्रैर्जेनो किंचिज्जदृच्छया अर्चते वा क्वचित्तत्र न व्यतिक्रियते बुधः न स्तुवितो न निन्देतो न स्तुवितो न निन्देतो कुर्वतः साधु असाधु वा वदतो गुणदोषाभ्यां वर्जितः समधिक् मुनिः न कुर्यात् न वदेत् किञ्चित् न ध्यायेत् साधु असाधु वा आत्मा रामो अनया वृत्ता विचरेत् जरवत् मुनिः शब्दो ब्रह्मणि निष्णातो न निष्णायत् परे यदि समस्तस्यो श्रमो फलो हि अधीनमिव खरतः शब्दो ब्रह्मणि निष्णातो न निष्णायत् परे यदि समस्तस्यो श्रमो फलो हि अधीनमिव खरतः गां दग्धो दोहां अशतिंच भार्यां देहं पराधीनम् अशत् प्रयाञ्च वित्तं तु अतिर्थे कृतम् अंगोवाचम् हीनां मय रक्षति दुःखदुःखी गां दुग्धो दोहां अशतिंच भार्यां देहं पराधीनम् अशत् प्रजाञ्च वित्त्वं तु अतिर्थे कृतमङ्गवाचं हीनां मया रक्षति दुःखदुःखी जस्यां नौमि पावनमङ्गो जस्यां नौमि पावनमङ्गो कर्म स्थितोद्भवो प्राणनिरोधस्य मस्य लीलावतारे इप्सित कर्म वा लीलावतारेप्सित जन्म वा जस्यां नौमि पवनमंगो जस्यां नौमि पवनमंगो कर्म स्थितोद्भवो प्राण निरोधमस्यो लीलावतारेप्सित जस्यां नौमि पवनमंगो जस्यां नौमि पवनमंगो कर्म स्थितोद्भवो प्राण निरोधमस्यो लीलावतारेप्सितो जन्म वाशाद् बन्ध्यां गिरं तां बिभ्रियात् न धीरः एवं जिज्ञासयापह्यो एवं जिज्ञासयापह्यो नानात्तो भ्रममात्मनि उपारमेद् विरजं मनो मय्यार्पो सर्वो वेगे यदि अनीशो धारयितुं मनो ब्रह्मणि निश्चलं मयि सर्वाणि कर्माणि निरपेक्षो समाचरो श्रद्धालुर्मत्कथा श्रेन्नन् सुभद्रा लोकपावनिः गायन्ननुस्मरन् कर्म जन्मो चाभिनयनो मुहु मदर्थे धर्मो कामार्थानचरन् मदोपाश्रयो लभते लभते निश्चलां भक्तिं मयि उद्धवो सनातने सत्सङ्गो लब्ध्या भक्त्या महिमां स उपासिता स वै मे दर्शितं सद्भिरञ्जसा विन्दते पदं श्री उद्धव वाचो साधुस्तवोत्तमश्लोको मतो कीदृग्विदः प्रभु भक्तिस्त्वयि उपोजुज्येत कीदृशी सद्भिरात्रिता श्री उद्धव वाचो साधुस्तवोत्तमश्लोको मतो कीदृग्विदः प्रभु भक्तिस्त्वयि उपोजुज्येत कीदृशी स्वाद्भिराद्रिता एतत् मे पुरुषाध्यक्षो लोक्याध्यक्षो जगत्प्रभु
प्रणतायानो रक्तायो प्रपन्नायो चकत्थताम त्वं ब्रह्म परमं भोमो पुरुषः प्रकृतेः परः अवतीर्ण ओषि भगवन् स्वेच्छोपात्तो पृथग् वपुः श्री भगवान् वाचो कृपालो रक्षितद्रोहो स्थितिक्षु सर्वदेहिनां सत्त्वसारो अनुवद्यात्मा समः सर्वोपकारकः कामैरहत धीर्दान्तो मृदुः शुचिरकिञ्चनः अनीहो मितभुक् शान्तः स्थिरो मच्छरणो मुनिः अप्रमत्तो गभीरात्मा धृतिमानो जितो षड्गुणः अमान्यमनदो कल्पो मैत्रो कारुणिकः कविः आज्ञायैव गुणानो दोषानो मया दिष्टानोऽपि शकानो धर्मान् संत्याज्यो यः सर्वान् मां भजेत स सत्तमः ज्ञात्याज्ञात्वाथो ज्ञात्याज्ञाताथो ज्ञात्याज्ञात्वाथो जेव इमां जावानो यश्चास्मि यदृशः भजन्ति अनन्य भावेन ते मे भक्तो तमामता मनलिंगो मद्भक्तो जनो मनलिंगो मद्भक्तो जनो दर्शनो स्पर्शनार्चनं परिचर्या स्तुतिः प्रभो गुणकर्मान् कीर्तनं मत्कथाश्रवणे श्रद्धा मत्कथाश्रवणे श्रद्धा मदनु ध्यानमुद्धव सर्वा सर्वलाभोपहरणं दास्येनात्मनिवेदनं मज्जन्मो कर्मकथनं ममो परमानुमोदनं गीतो ताण्डवो बादित्रो गोष्ठीभिर्मद्गृहोत्सवः यात्राबलिविधानञ्च यात्राबलिविधानञ्च सर्वो वार्षिकपर्वसु वैदिकी तान्त्रिकी दीक्षा मदीयव्रतधारणं ममार्षास्थापने श्रद्धा सतोः संहृतो च दमः उद्यानोपवनक्रीडो पुरोमन्दिरकर्मणि सन्मार्जनो उपलेपाभ्यां सेको मण्डलवर्तनै गृहोशुश्रूषणं मह्यं दासवद् यद् अमायया अमानित्वम् अदम्भित्वं कृतस्वापरीकीर्तनम् अपि दीपावलोकं मे नोपो जुञ्याद् निवेदितम् अमानित्वम् अदम्भित्वं कृतस्वापरीकीर्तनम् अपि दीपावलोकं मे नोपो जुञ्याद् निवेदितम् यद् इष्टतमं लोके यच्चाति प्रियमात्मनः तत्तद् निवेदयत् मह्यं तदानन्तायो कल्पते सूर्यो अग्निर्ब्राह्मणो गावो वैष्णवः खं मरुज्जलम् सूर्यो अग्निर्ब्राह्मणो गावो वैष्णवः खं मरुज्जलम् भूरात्मा सर्वभूतानि भद्रो पूजापदानि मे सूर्ये तु विद्यया तर्या हविषाग्नो जजेत मां सूर्ये तु विद्यया तर्या हविष्वाग्नो जजेत मां अतिथेन तु विप्राग्रे गोषु अंगो जवसादीना वैष्णवे बंधु सत्कृत्ता हृदि खे ध्यान निष्ठया वायो मुखो धियातो ये द्रव्यै स्तयो पुरस्कृतै स्थंडिले मंत्रो हृदयैर्
भोगैर आत्मानम आत्मनि क्षेत्रज्ञं सर्वभूतेषु समप्येनो जजेत माम धिष्णेषु इति एषु धिष्णेषु इति एषु धिष्णेषु इति धिष्णेषु इति एतेषु मदरूपं शंखचक्रगदाम्बुजै युक्तं चतुर्भुजं शान्तं धायत् नार्चेत् समाहितः इष्टा पूर्तेर्न माम् एवं जो जजेत समाहितः लभते मयि स्वद्भक्तिं मश्रितिः साधु सेवया प्रायेण भक्तियोगेन सत्संगेन विनोद्भव नोपाय विद्वते स्वध्वृं प्रयाणं हि सतामहं प्रायेण भक्तियोगेन सत्संगेन विनोद्भव नोपायो विद्यते सध्रं प्रयाणं हि सतामहं अथैतत् परमं गुह्यं श्रृण्वतो यदुनन्दनो सुगोपम् अपि वक्ष्यामि त्वं मे भृत्वः सुहृत् सखा इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्याम् एकादश स्कन्धे भगवद उद्धव संवादे एकादशो अध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्याम् एकादश स्कन्धे द्वादश अध्यायः प्रारम्भः। श्री भगवान् वाचो न रोधयति माम् योगो न सांख्यं धर्मो एव च न श्रद्धायोस्तपस्त्यागो नेष्टा पूर्तं न दक्षिणा व्रतानि यज्ञश्छन्द्यांसि तीर्थानि नियमा यमः यथावरुन्धे सत्संगः सर्वसंगा पहो हिमाम। श्री भगवान वाच न रोधयति माम् योगो न सांख्यं धर्म एव च न श्रद्धायोस्तपस्त्यागो नेष्टा पूर्तं न दक्षिणा व्रतानि यज्ञश्छन्द्यांसि तीर्थानि नियमा यमः यथा अवरुन्धे सत्सङ्गः सर्वसङ्गा पहो हिमाम्। सत्सङ्गेन हि दैत्येया जातुधाना मृगा खगः गन्धर्वाप्सरसो नागः सिद्धाश्चरणगुह्यकः विद्याधरा मनुष्येषु वैश्यः शूद्रः स्त्रियोऽन्तजः रजोस्तमो प्रकृतयोस्तस्मिंस्तस्मिन् युगे अनग बहवो मत्पदं प्राप्ता त्राष्टाकयाधवादयोः बहवो मत्पदं प्राप्ता त्राष्टोकयाधवादयोः बहवो मत्पदं प्राप्ता त्राष्टोकयाधवादयोः वृषपर्वावलिर्वानमयश्चाथो विभीषणः सुग्रीव हनुमान् नृक्षो गजो गृद्धो वनिकपतो व्याधः कुबजा व्रजे गोपो यज्ञपत्नस्तथा परि तेनाधीत सुतिगणा नोपासीत महत्तमः आवृतात्तप्त तपस सत्संज्ञात्मम् उपागतः। केवलेन हि भावेन केवलेन हि भावेन गोपो गावो नगा मृगः जे अन्ये मूढधियो नागः सिद्ध्या ममीयूरञ्जसा जं न योगेन सङ्ख्येन दानव्रतो तपोऽध्वरै व्याख्या श्राद्धायो संन्यासै प्राप्नुयाद् यत्नवान् अपि रामेण स्वार्धं मथुरां प्रणीते स्वाफलकीना मय्यनुरक्तचित्तः विगारो भावेन न मे वियोगो तीव्राधरो अन्यं ददृशु सुखायु
रामेनो स्वार्धम मथुराम प्रणीते स्वाफल की नयी अनुरक्त चित्ता बिगाड़ भावे नौमे वियोगो वियोगो तीव्राधयो अन्यम ददृशु सुखायो तास्ता क्षपः पृष्ठो तमेन नीता मयैवो वृंदावनो गोचरणे गोचरेण खनार्दवत्ता खनार्दवत्ता पुनरंगुतासम हीना मया कल्पसमाबभूव ताना विदन मयि अनुरक्तो बद्धदियः ता ना अविदन मयि अनुरा अनुसंगो बद्धदियः ता ना विदन मयि अनुसंग बद्धदियः स्वम आत्मानम मम मदस तथेदं तानाविदं मयि अनुसंगबद्ध धियः स्वम् आत्मानं मदहस्तथेदं जया समाधो मुनियो उद्धितो ये नद्दः प्रविष्ट एव नाम रूपे मत्कामारमणं जारं मसो रूपो विद अबलः ब्रह्मो मां परमं प्रापुः संज्ञात छतो सहस्रशः तस्मात् त्वम् उद्धवो उत्सृज्यो चोदनान् प्रतिचोदनान् प्रवृत्तिंच निवृत्तिंच श्रोतव्यं श्रुतमेव च मामेकमेव शरणमात्मनं सर्वदेहिनां जाहि सर्वात्मभावेन मया स्याहि अकुतो भयो ममेकमेव शरणम् आत्मनम् सर्वदेहिनाम् याहि सर्वात्मभावेन मया स्याहि अकुतो भयः श्री उद्धव वाचो संशयोः श्रृण्वतो वाचम् तवो योगेश्वरेश्वर न निवर्ततो आत्मस्थो जेनो ब्रह्मति मे मनः श्री भगवान वाचो स एषो जीवो विवरो प्रसूतिः प्राणेन घोषेण गुहां प्रविष्टः मनोमयं सूक्ष्मं उपेत्त रूपं मात्रा स्वरोवर्ण इति स्तविष्टः यथा अनलः खे अनिलो बंधु रुक्ष्मा बलेन द्वारुणी अधिमत्थमानः अनुहु प्रजातो हविषा समिद्धति तथैव मे व्यक्तिरियं हिबानी एवं गतिः कर्म गतिर्विसर्गो घ्राणो रसोद्रिक् स्पर्शो श्रुतिश्च संकल्पो विज्ञानमथाभिमानः सूत्रं रजः सत्तो तमो विकारः अयं हि जीवस्त्रिविद् अवजो योनिरव्यक्तो एको वयसा सद्धः अयम् हि जीवो स्त्रीवित् अब्जो योनिरव्याक्त एको वयसा स आद्धः विश्लिष्टशक्तिर्बहुधेव भाति विश्लिष्टशक्तिर्बहुधेव भाति बीजानी योनिनं प्रतिपद्यो यद्वत् यस्मिन् इदं प्रतम अशेषमोतम् जस्मिन् इदं प्रोतम अशेषमोतम् पटो यथा तन्तु वितान संस्थ एष ज ए जस्मिन् जस्मिन् इदं जस्मिन् इदं प्रोतम अशेषमोतम् पटो यथा तन्तु वितान संस्थ य एष संसारतरुः पुराणः
कर्मात्मकः पुष्पफले पशुते दे अश्वबीजे दे अश्वबीजे दे दे अश्वबीजे शतो मूल स्त्रीनालः पंचस्कंदो पंचो रसो प्रसूतिः दशैकशाखो दिसुपर्णो नीलो स्त्री बलकलु दिफलो अर्कं प्रविष्टः अदन्ति चैकं फलमस्यो गृध्वा ग्रामीचरा एको एकम अरण्यवासः हंसाज एकम बहुरूपम मिज्जोयर मायामयम वेदो सवेदो वेदम अदन्ति अदन्ति चैकम फलमस्यो गृद्धा ग्रामे चरामेकम अरण्यवासः हंसाय एकम बहुरूपम मिज्जोयर मायामयम वेदो सवेदो वेदम एवं गुरुपासनैकभक्त्या विद्याकुटरेन सितेन धीरः बिभ्रिश्चो जीवाशयमयम् अप्रमत्तो सम्पद्य चात्मनम् अथो दयास्त्रम् इति श्रीमद्भागवत महाप्रभु परमहंससंहितायां वैयासिक्यां एकादशस्कन्धे श्रीभगवद् उद्धवसंवादे द्वादशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिक्यां एकादशस्कन्धे त्रयोदशोऽध्यायः प्रारम्भः। श्रीभगवान् उवाच सत्यं रजस्तम इति गुणा बुद्धेर्न चात्मनः सत्येन अन्नतमो हन्यात् सत्यं सत्येन चैव हि सत्याद् धर्मो भवेद् वृद्ध्यात् पुंसो मद्भक्तिलक्षणः सत्तिकोपासया सत्तिकोपासया सत्यं ततो धर्मो प्रवर्तते धर्मो रजस्तमो हन्यात् सत्तो वृद्धिरनुत्तमः आशु नश्यति तन्मूलो हि अधर्मो उभये हते आगमो अपह प्रजा आगमो अपह प्रजा देशः कालः कर्म च जन्म च ध्यानं मन्त्रो अथो संस्कारो दशैते गुणहेतवः यत्तत् सात्विकम् एवैषां यद्यद् वृद्धाः प्रचक्षते निन्दन्ति तामसं त्वत् तद्राजसं तदुपेक्षितं सात्विकान्येव सात्विकान्येव सेवेतो पुमानो सत्तो विवृद्धये ततो धर्मः स्ततो ज्ञानं यावद् श्रुतिरपोहनं वेणुसंघर्षजो बह्निर्गदभ्यासम्मति तद् तद्वनम् एवं गुणो वत्ता यजो देहो सम्मति तत्क्रियः वेणुसंघर्षजो बह्निर्दग्ध्वा सम्मति तद्वनम् एवं गुणो वत्ता यजो देहो सम्मति तत्क्रियः। श्री उद्धव उवाच विदन्ति मर्त्या प्रायेण विषयानो पदमापदं तथापि भुञ्जते कृष्ण त्वत्कथं स्वखराजवत् श्री उद्धव उवाच विदन्ति मर्त्या प्रायेण विषयानो पदमापदं तथापि भुञ्जते कृष्ण तत्कथं स्वखराजवत् श्री भगवान् उवाच अहम् इति अन्यथा बुद्धि श्री भगवान् उवाच
अहम इति अन्यथा बुद्धि प्रमत्तस्यो यथा हृदि उत्सर्पति रजो घोरम ततो वैकारिकं मनः रजो युक्तस्यो मनसः संकल्पः सविकल्पकः ततो कामो गुणध्यानात् दुस्सह साध्वि दुर्मते करोति कामवशगः कर्माणि अभिजितेन्द्रियः दुःखोदर्कानि सम्पश्यन् रजो वेगविमोहितः रजोस्तमभ्यां यदपि विद्वान् विक्षिप्तधि पुनः अतन्द्रितो मनो युञ्जन् दोषो दृष्टिर्न सज्जति अप्रमत्तो अनुयुञ्जितो मनो मय्यार्पयन् शनै अनिर्भिन्नो यथा कालं जितो शासो जितासनः एतावान् जोगो आदिष्टो मत्शिष्यै शनकादिभिः सर्वतो मनो आकृष्य मयि अध्यावेशति यथा से उद्धववाचो यदा त्वं शनकादिभ्यो येन रूपेण केशवो योगम आदिष्टोवान एतद् रूपम इच्छामि भेदितुम् श्री भगवान वाचो पुत्रा हिरण्यगर्भस्य मानसः सनकादयोः प्रपच्छो पीतरं सूक्ष्मां योगश्वैकान्तिकं गतिं श्री सनकादयोचु गुणेष्वाभिशते चेतो गुणाश्चेतसि च प्रभु कथम अन्यो अन्यो संत्यागो मुमुक्षो रति तितीर्षो से भगवान वाचो एवं पृष्टो महादेवः स्वयं भूर्भूत भावनः धायमानः प्रश्न बीजं नाभपद्यत कर्मधि शामां चिंतयत् सामां चिंतय देवः प्रश्नो बारो तितिर्षया तस्याहं हंसरूपेण सकाशम अगमं तदा दृष्ट्वा मां त उपपृज्य कृत्वा पदाभिबन्धनं ब्राह्मणम् अग्रतो कृत्वा प्रपच्छु को भवान् इति अहम् मुनिभिः पृष्टः तत्त्वजिज्ञासुभिस्तदा तदवोच अहम् तेभ्योस्तदुद्धवो निबोधमि वस्तुनो यदि अनानत्तो आत्मनः प्रश्न ईदृशः कथं घटेतो वो विप्रा वक्तुर्वा मे क आश्रयोः पञ्चात्मकेषु भूतेषु समानेषु च वस्तुतः को भवान् इति वः प्रश्नो वाचारम्भो हि अनर्थकः मनसा वचसा दृष्टा गृह्यते अन्यैरोऽपि इन्द्रियै अहमेव न मत्तो अन्नोदिति बुद्धोद्धमञ्जसा मनसा वचसा दृष्टा गृह्यते अन्यैरोऽपि इन्द्रियै अहमेव न मत्तो अन्नोदिति बुद्धोद्धो मञ्जसा गुणेषु अभीषते चेतो गुणेषु अभीषते चेतो गुणाश्चेतसि च प्रजः जीवस्य देहो उभयम् गुणाश्चेतो मदात्मनः गुणेषु चाभिषत् चित्यम् अभिक्षणं गुणसेवया गुणांश्च चित्त्यो प्रभवा मद्रूपो उभयम् त्यजेत् जाग्रत स्वप्नो सुषुप्तञ्च गुणतो बुद्धिवृत्तयोः तासां विलक्षण जीवः साक्षित्तेन विनिश्चितः
जर्हि संस्कृति बंधो अयम आत्मनो गुणवृत्तिदः मयि तुर्ये स्थितो यह्यात् त्यागहस्तद् गुणचेतसाम् अहंकारो कृतं बंध्यम आत्मनो अर्थो विपर्जयम् विद्वानो निर्विद्यो संसारो चिंतां तुर्ये स्थित्वात्तयत् जावद् नानार्थधि जावद् नानार्थधि पुंसो न निवर्तित युक्तिभिः जागर्ति अपि स्वप्नान् अज्ञः स्वप्ने जागरणं यथा असत्याद् असत्याद् आत्मनो अन्येषाम् असत्त्वात् आत्मनो अन्येषाम् भवानां तत्कृतोभिधा गतयो हेतवश्चास्यो मृषा स्वप्नो दृशो यथा जो जागरे बहिरनुक्षणो धर्मीण अर्थानो भुङ्क्ते समस्त करणैर्हृदि त्वत् सदृक्षान् सदृक्षान् जो जागरे बहिरनुक्षणो धर्मीण अर्थानो भुङ्क्ते समस्त करणैर्हृदि त्वत् सदृक्षान् स्वप्ने सुषुप्ते उपसंहरति स एकः स्मृत्वान्वयात् त्रिगुणवृत्तिदृगीन्द्रियेश एवं प्रमिष्यो गुणतो मनसोऽस्त्रावस्था मनमायया मयि कृता इति निश्चितार्थः संच्छिद्धो हार्दम अनुमानसो दुक्ति तृक्ष्णो ज्ञानासीन भजतु माखीरो संशयाधिम एवं ब्रमिष्यो गुणतो मनसोऽस्त्रावस्था मन मायया मयि कृता इति निश्चितार्थः संच्छिद्धो हार्दम अनुमानसो दुक्ति मानसो दुक्ति तीक्ष्णो ज्ञानसीना भजतो हो माखिलो संशयाधिम इक्षेत बिभ्रादिदं मनसो विलासं दृष्टं विनष्टमति लोलो लोलम मलात चक्रम इक्षेत बिभ्रमत इदं मनसो विलासं दृष्टं विनष्टो मति लोलम अलात चक्रम विज्ञानम एको मुरुधेवो विभाति माया स्वप्नो स्त्रीधा गुण विसर्ग कृतो विकल्पः दृष्टिं ततो प्रति निवर्तो निवृत्तो तृष्णो तुसिं भवेद् निजो सुखानुभवो निरीह संदृश्यते क्व च जदीदं अवस्तु बुद्ध्या त्यक्तं भ्रमायुन भवेद् श्रीतिरानिपातात् देहंच नस्वरम अवस्थितमुत्थितम देहंच नस्वरम अवस्थितमुत्थितम वा सिद्धो न पश्यति ततो अद्धगमत् स्वरूपम नैवादपेतमुतो नैवादपेतमुतो दैवो वशादुपेतम वासो यथा परिकृतम मदिरा मदांध देहो योपि दैव वशगो देहो योपि दैव वशगो देहो योपि दैव वशगो हो खलु कर्म यावत् स्वारंभकं प्रति समीक्षतो एव शाशु तं स प्रपंचमधीरूरा समाधि योगः स्वप्नं पुनर्न भजति प्रतिबोध वस्तु मयैतद् उक्तं वो विप्रागुह्यं यत् साङ्खो योगयोः
जनितम आगतम यज्ञम युष्माद्धर्मो विवक्षया अहम योगस्य सांख्यस्य सत्यस्य ऋतस्य च अगेन अहम योगस्य सांख्यस्य सत्यस्य ऋतस्य तेयसः परायणं द्विजो श्रेष्ठः श्रियः कीर्तेद कीर्तेर्दमस्य च अहम योगस्य सांख्यस्य सत्यस्य ऋतस्य तेयसः परायणं द्विजो श्रेष्ठः श्रियः कीर्तेर्दमस्य च मां भजन्ति गुणः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियमात्मनं समासंज्ञादयोः गुणः मां भजन्ति गुणः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियमात्मनं सम्यासंज्ञादयो अगुणः इति मे छिन्नो सन्दोहा इति मे छिन्नो सन्दोहा मुनयोः सनुकादयोः सभाजयित्वपरया भक्त्या गृह्णतो संस्तवै त्वयिरहं पूजितः सम्यक् संस्तुतः परमऋषिभिः प्रत्ययायो स्वकं धाम पश्यतुः परमेश्चिनः इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां एकादश स्कंदे त्रयोदशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां एकादश स्कंदे चतुर्दशोऽध्यायः प्रारंभः। श्री उद्धव उवाच वदन्ति कृष्णो श्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पो प्राधान्यम् उताहो एको मुक्षता भवतो उदाहृतः स्वामी भक्तियोगो अनपेक्षितः निराश्यो सर्वतोः संयम जेनो मय्याभिषेत् मनः। श्री भगवान वाचो कालेन नष्टा प्रलये बानीयं वेद संहिता मयादो ब्रह्मणे प्रोक्ता धर्मो यस्यां मदात्मकः तेनो प्रोक्त्या च पुत्रायो मनवे पूर्वजायसा ततो भृग्वादयो अग्रिन्नं सप्तो ब्रह्म महर्षयो तेभ्यो पितृभ्योस्तत्पुत्रा देवो दानो बगुह्यकः मनुष्यः सिद्धगन्धर्वः सविद्याद्धरोश्चारणा किं देवः किन्नरः नागा रक्षः किं पुरुषादयोः बहोभ्यस्तेषां प्रकृतयो रजः सत्त्वो तमो भुवः जाभिर्भूतानि भिद्यन्ते भूतानां मतयोस्तथा यथा प्रकृति सर्वेषां चित्ता वाचो स्रवन्ति जाभिर्भूतानि भिद्यन्ते भूतानां मतयोस्तथा यथा प्रकृति सर्वेषां चित्ता वाचो स्रवन्ति एवं प्रकृति वैचित्रात् भिद्यन्ते मतयो नृणां पारम्पर्येन केषाञ्चित् पशन्दो मतयो अपरे मन्मायामहितो धियः पुरुषः पुरुषर्षभो श्रेयो वदन्ति अनेकान्तम् यथा कर्म यथा रुचि मन्मायामहितो धियः पुरुषः पुरुषर्षभो श्रेयो वदन्ति अनेकान्तम् यथा कर्म यथा रुचि धर्म एके यशश्चान्ये कामं सत्यं दमं समं
अन्ये वदन्ति स्वार्थं वा ऐश्वर्यं त्यागो भोजनं केचिद् यज्ञो तपोदानं व्रतानि नियमानु यमानु आद्यान्तबन्तो एवैषां लोकाः कर्म विनिर्मितः दुःखोदारकः स्तमो निष्ठः क्षुद्रानन्द्यासुचारपितः मय्यार्पितात्मनः सभ्यो निरपेक्षश्च सर्वतो मयात्मना सुखं यत्त्वत्कुतः सद्विषयात्मनम् अकिञ्चनस्य दान्तस्य शान्तस्य समचेतसः मया सन्तुष्टमनसो सर्वः सुखमया दिशः न पारमेष्टं न महेन्द्रधिष्णं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा अपुनर्भवं वा मर्यार्पित्वात्मेच्छति माद्विना अन्यत् न पारमेष्टं न महेन्द्रधिष्णं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा मय्यार्पितात्मेच्छति माद्विना अन्यत् न तथा मे प्रियतमो आत्मजनिर्न शङ्करो न च शङ्करशनो न श्री नैव आत्मा च यथा भवान् निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनं अनुव्रजामि अहं नित्यं पूजयति अङ्ग्रेणुवि निष्किञ्चनस्य मयि अनुरक्तचेतसः शान्ता महान्त अखिलजीववत्सलः कामैरणालब्धधियो जुषन्ति ते जन्नैरपेक्षं न विदुः सुखं मम निष्किञ्चना मयि अनुरक्तचेतसः शान्त्या महान्तो अखिलजीववत्सलः कामैरणालब्धधियो जुषन्ति ते जन्नैरपेक्षं न विदुः सुखं मम बद्धमानोऽपि मद्भक्तो विषयैरजितेन्द्रियः प्रायः प्रगलभया भक्त्या विषयैर्नाभिभूयते यथाग्निः सुसमृद्धार्चि करोति एधांसि भस्मस्यात् तथा मद्विषया भक्ति उरुद्भवेनांसि कृष्णसः यथाग्निः सुसमृद्ध्वार्चिः करोति एधां शिवस्मस्यात् तथा मद्विषया भक्तिरुद्धन्नैवांसि कृष्णसः न साधयति मां योगो न संख्यां धर्म उद्धव न साधयति मां योगो न सांख्यं धर्म उद्धव न श्रद्धायोस्तपस्त्यागो यथा भक्तिर्मम ऊर्जिता भक्त्या अहम् एकया ग्राह्य श्रद्धयात्मा प्रियः सतां भक्तिः पुनातिमन्निष्ठा स्वापाकान् ओपि सम्भवात् धर्मो सत्त्वोदयो उपेतो विद्या वा तपसान्निता मद्भक्त्यापेतो मात्मानं न सम्मां प्रपूनातिः कथं विना रोमहर्षं द्रवता चेतसा विनानन्दाश्रु कलया शुद्धेद्भक्त्या विनाशयोः वाग्गद्गदया द्रवते यस्य चित्तं रुदोति अभिघ्नं हसति क्वचिच्च विलज्ज उद्गायति नित्वते च मद्भक्तियुक्तभुवनं पुनाति यथा अग्निना हेमोमलं जहाति ध्वातं पुनः स्वं भजति च रूपं
जथा अग्निना हेमो मलम जथा अग्निना हेम मलम जहाति ध्वात्मं पुनः स्वं भजति च रूपम् आत्मा चो कर्मानुसयम् विधूयो मद भक्ति योगेन भजति अथो मा यथा यथयात्मा परिमिज्यते असो मत्पुण्य गाथा श्रवणाभिधानै तथा तथपश्यति वस्तु सूक्ष्मं चक्षुर्यथैव अञ्जनो संप्रयुक्तं विषयानो धयतश्चित्तं विषयेषु विसज्जति मामनुस्मरतश्चित्तं मयि एव प्रविलीयते तस्माद् अशदाभिध्वानं यथा स्वप्नं मनोरथं तस्माद् अशदाभिध्वानं यथा स्वप्नो मनोरथं हित्वा मयि समाधत्सो मनो मद्भावभावितं स्त्रीणां स्त्रीसंगिनां संयम त्यक्त्वा दूरतो आत्मवान् खेमे विविक्तो आसीनश्चिन्तयेत् माम् अतन्द्रितः न तथा शो भवेत् क्लेशो बन्धुश्चान्न प्रसङ्गतः यसीत् संज्ञादि यथा पुंसो तथा तत्सङ्गी सङ्गतः शिवदौवाचो यथा त्वं यत् शिवदौवाचो यथा त्वं अरविन्दाक्षो जादृशम्बा जदात्मकं धायेत् मुमुक्षोरे तत्मे ध्यानं मे वक्तुमर्हसि श्री भगवान वाचो समो आसनो आसीनः समो कायो यथा सुखं हस्तौ उत्सङ्गो आधायो स्वनाशाग्रो कृते क्षणः प्राणशो श्रोधयेत् मार्गं पूरकुम्भकरे चकै विपर्जयेनापि शनैरभ्यासेत् निर्जितेन्द्रियः हृदि अविच्छिन्नमोङ्कारं घण्टनादं विशोर्णवत् प्राणेन उद्दीर्यो तत्राथ पुनः संवेशयेत् स्वरम् एवं प्रणवो संयुक्तं प्राणमेव समभसेत् दशो क्रीत्वस्त्रीषणवम् एवं प्रणवो संयुक्तं प्राणमेव समभषेत् दशो कृत्वस्त्रीषवर्णं माशादर्वाग्जितो जितानिलः एवं प्रणवो संयुक्तं प्राणमेव समभषेत् दशो कृत्वस्त्रीषवर्णं माशादर्वाग्जितानिलः हृत्पुण्डरीकम् अन्तःस्थ मूर्धो नालमधोमुखं ध्यात्योर्ध्वोर्ध्वमुखोन् मुन्निद्रोमष्टपत्रं सकर्णिकं कर्णिकायां नश्येत् सूर्ये सूर्यसोमाग्नेनोत्तरोत्तरं वह्नि मध्ये स्मरेत् रूपं ममैतद्ध्यानमङ्गलं समं प्रशान्तं सुमुखं दीर्घोचारु चतुर्भुजं सुचारु सुन्दरग्रीवं सुकुपलं शुचिस्मितं समानकर्णभिन्नस्तुस्फुरत्मकरकुण्डलम् हेमाम्बरं घनश्यामं शिवत्सो श्रीनिकेतनं शङ्खचक्रोगदा पद्मो वनमाला विभूषितं नुपूरैर्बिलषत्पादं कौस्तुभो प्रभयाजुतं दुमत्किरीटकटको कोटिसूत्राङ्गदायुधं सर्वाङ्गसुन्दरं हृद्वं प्रसादसुमुखे क्षणं सुकुमार अभिधायत् सर्वाङ्गेषु मनो दधत् इन्द्रियाणि इन्द्रियार्थेभ्यो मनसा कृष्यो त्वन्मनः
बुद्ध्वा स्वारथि धीरः प्रणमेद मयि सर्वतः प्रणमेद मयि सर्वतः त्वत् सर्वो व्यापकं चित्यं आकृष्यैकत्रोधारयत् अन्यानि चिन्तयेत् भूयः सुस्मितं भावयेद् मुखं तत्रो लब्धपदं चित्यं आकृष्यो भूमि धारयेत् तच्च त्यक्त्वा मदारोहो न किञ्चिद् ओपि चिन्तयेत् एवं समाहितमतिर् मामेवात्मानम् आत्मनि विचष्टे मयि सर्वात्मन ज्योतिर्ज्योतिषी संयुतं धनेन धनेन इत्थं सुतिव्रेण युञ्जतो योगिनो मनः संयाश्वति असु निर्वाणम् धनेन इत्थं सुतिव्रेण युञ्जतो योगिनो मनः संयास्वति आसु निर्वाणं द्रव्यो ज्ञानो क्रिया भ्रमः इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्षां एकादश स्कन्धे श्री भगवान उद्धव संवादे चतुर्दशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्षां एकादश स्कन्धे पञ्चोदशोऽध्यायः प्रारम्भः। श्री भगवान् उवाच जितेन्द्रियस्य युक्तस्य जितो साहसस्य देहिनः मयि धायतश्चेत् उपतिष्ठन्ति सिद्धयो। श्री उद्धव उवाच कया धरणया काश्चित् कथं सित् सिद्धिरच्युतो कोतिवा सिद्धयो ब्रूहि योगिनां सिद्धदो भवान्। श्री भगवान् वाचो सिद्धयो अष्टादशो प्रोक्त्या धारणा योगोपारगै तासाम् अष्टमो मत्प्रधाना दशैव गुणहेतवः अनिमा महिमा मूर्तेर्लघिमा प्राप्तिरेन्द्रियै प्रकाम्यं श्रुतो दृष्टेषु शक्तिपेरणमीषिता गुणेषु असङ्गो वशिता यत्कामः स्तद्वशति एतां सिद्धयोः सोमो अष्टावोत्पत्तिकामतः अनुर्मेर्मत्यं देहे अस्मिन् दूरोश्रवणदर्शनं मनोजवः कामरूपं परकायो प्रवेशनं स्वच्छन्दमृत्युर्देवानां सहो क्रीडानुदर्शनं यथा सङ्कल्पो संसिद्धिर्राज्ञा अप्रतिहता गतिः त्रिकालज्ञत्वम् अदन्द्यं परोचित्तादि अभिज्ञता अग्नि अर्काम्बो विषादीनां प्रतिष्ठम्बो अपरायययोः त्रिकालज्ञत्वम् अदन्द्यं परोचित्तादि अभिज्ञता अग्नि अर्काम्बो विषादीनां प्रतिष्ठम्बो अपरायययोः एताश्चोद्देशतः प्रक्त्या योगो धारणो सिद्धयोः जया धारणया या सत् यथा वा साद् निबोध मे भूतो सूक्ष्मात्मनि मयि मन्मात्रं धारयेत् मनः अनिमानम् अवाप्नोति तन्मात्रो उपासको मम महत्तत्यात्मनि मयि
यथासंस्थं मनु ददत् महत् महत्तत्यात्मनि मयि यथासंस्थं मनु ददत् महिमानम् अवप्नोति भूतानां च पृथक् पृथक् परमानुमयि चित्त्यं भूतानां मयि रञ्जयन् कालो सूक्ष्मात्मोत्तां योगी लोघीमानम् अवाप्नुयात् परमानुमयि चित्त्वं भूतानां मयि रञ्जयन् कालो सूक्ष्मात्मोत्तां योगी लोघीमानम् अवाप्नुयात् धारयन् मयि अहं तत्ते मनो वैकारिक अखिलं सर्वेन्द्रियाणाम् आत्मत्वं प्राप्तिं प्राप्नोति मनमनः महत्वात्मनि यः सूत्रे धारयेत् मयि मानसं प्रकामं पारमिष्ठं मे विन्दते अव्याप्तजनमनः विष्णोत्राधीश्वरे चित्त्यं धारयेत् कालो विग्रहे स ईशित्वम् अवाप्नोति क्षेत्रज्ञो क्षेत्रोचोदनां नारायणे तुर्याख्ये भगवद् शब्दो शब्दिते मनोमर्यादधत् योगी मद्धर्मावशितामियात् निर्गुणे ब्रह्मणि मयि धारयन् विशतं मनः परमानन्दम् आप्नोति यत्रो कामो अवसीयते श्वेतोद्दीपो पतौ चित्तं शुद्धे धर्ममयि मयि धारयन् श्वेतो त्वां याति शरोर्मिरोहितो नरः मय्याकाशात्मनि प्राणी मनसा घोषम् उद्वहन् तत्रोपलब्ध्या भूतानां हंसो वाचः शृणोति असौ चक्षुस्त्रष्टोरिसंयोज्य त्रष्टारम् ओपि चक्षुषि मां तत्रो मनसाधायन् विश्वं पश्यति दूरतः मनो मयि सुसंयोज्य मनो मयि सुसंयोज्य देहं तदनु वायुना मद्धारणानुभावेन तत्रात्मा यत्र वै मनः मनो मयि सुसंयोज्य देहं तदनु वायुना मद्धारणानुभावेन यत्रात्मा यत्र वै मनः यदा मनो उपादायो यद्यद्रूपं बुभूषति तत्तद् भवेत् मनोरूपं यद्योगो वरमाश्रयः परकायं विशन् सिद्धो आत्मानं तत्रो भावयेत् पिण्डं हित्वा विशेत् पिण्डं हित्वा विशेत् प्राणो वायुभूतः सरङ्घ्रिवत् परकायं विशन् सिद्धो आत्मानं तत्रो भावयेत् पिण्डं हित्वा विशेत् प्राणो वायुभूतः सरङ्घ्रिवत् प्राश्नीयापीड्यो गुदं प्राणं हृद्दुरः कण्ठो मूर्धसु आरोप्यो ब्रह्मरन्ध्रेण ब्रह्म नित्योत्श्रियेत्वनुं प्राश्नीयापीड्यो गुदं प्राणं हृदुरोः कण्ठमूर्धसु आरोप्यो ब्रह्मरन्ध्रेण ब्रह्म नित्योत्सृजेत्तनुं विहोरिशन् सुडाक्रीडे मत्स्थं सत्यं विभावयेत्
विमानेन उपोतिष्ठन्ति सत्तो वृत्तिः सुरस्त्रियः यथा संकल्पयेत् बुद्ध्या यदा वा मत्परहो पुमान् मयि सत्ते मनो युञ्जंस्तथा तद् समुपाशनुते जो वै मद्भावम् आपन्यो इषितुर्वशितुः पुमान् कुतश्चित् न विहन्येत तस्योचाज्ञा यथा मम मद्भक्त्या शुद्धो सत्त्वस्य योगिनो धारणाविदः तस्योत्रैकालिकी बुद्धेर्जन्म मृत्यु उपबृंहिता अग्नादिभिर्न हन्येत मुनेर्जोगोमयं वपुः मद्योगाश्रान्तो चित्तस्य जादुसाम् उदकाम् यथा मद्विभूतिरभिध्यायन् श्रीवात्शास्त्रो विभूषितः ध्वजातो पत्रो व्याजनै स भवेद् परा च भवेद् अपराजितः उपासकस्य ममेवम् योगधारो नया मुनेः सिद्धयोः पूर्वकथिता उपोतिष्ठति अशेषतः जितेन्द्रियस्य दान्तस्य जितो शाशात्मनो मुनेः मद्धारणां धारयतः कासा सिद्धिसुदुर्लभा अन्तरायानो अन्तरायणो वदन्त्येता अन्तरायणो वदन्त्येता दुञ्जतो योगमुत्तमं मया सम्पद्यमानस्य कालो क्षपणहेतवः जन्मौषधी तपोमन्त्रैर्यावतीरिहो सिद्धयोः योगेनाप्नोति त्वा सर्वानान्यैर्जोगो गतिं व्रजेत् सर्वासामोऽपि सिद्धीनां हेतुः पतिरहं प्रभो अहं योगस्य साङ्ख्यस्य धर्मस्य ब्रह्मवादिनां अहम् आत्मान्तरो बाह्यो अनावृतः सर्वदेहिनां यथा भूतानि भूतेषु बहिरन्तः स्वयं तथा इति श्रीमद्भागवत महापुर परमहंस संहितायां वैयासिक्षां एकादशस्कन्दे श्रीभगवद् उद्धव संवादे पञ्चोदशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुर परमहंस संहितायां वैयासिक्षां एकादशस्कन्धे षोडशोऽध्यायः प्रारम्भः। से उद्धवाच त्वं ब्रह्म परमं साक्षात् अनादि अन्तम् अपावृतं। से उद्धवाच त्वं ब्रह्म परमं साक्षात् अनादि अन्तम् अपावृतं सर्वेषामपि भवानां सर्वेषामपि भावानां त्राणस्थितोपयोद्धवः उच्चावचेषु भूतेषु दुर्गेयम् अकृतात्मभिः उपासते त्वां भगवन् यथा तत्तेन ब्राह्मणः येषु च भावेषु भक्त्या त्वं परमर्षयुः उपासीनः प्रपद्यन्ते संसिद्धिं तद्वदस्य मे गुरो चरसि भूतात्मा भूतानां भूतभावनो न त्वं पश्यन्ति भूतानि पश्यन्त्वं महितानि ते याः काश्च भूमौ दिवि वैरसायम्
विभूतयो दीक्षो महाविभूते ता मयाक्षाहि अनुभावितास्ते नमामि ते तीर्थोपदाङ्घ्रिपद्मं। श्री भगवान वाचो एवं एतद् अहम् पृष्ठः प्रश्नम् प्रश्नविदाम्बरु जुजुत्सुना विनोसने शपत्नैरर्जुनेन वै ज्ञात्वा याति वधम् गार्ह्यम् अधर्मं राज्यहेतुकं ततो निर्वित्तो हन्त्याहम् अहो अयम् इति लौकिकः। स तदा पुरुषो व्याघ्रो मुक्ता मे प्रतिबोधितः अभ्यो वासतो मामेवं यथा त्वं रणमूर्धनि अहम् आत्मोद्भवो मामीशां भूतानां सुहृदीश्वरो अहम् सर्वाणि भूतानि तेषां स्थित्युद्भवाप्पयोः अहम् गोतिर्गोतिमतां कालो कलयतामहम् गुणानाञ्चापि अहम् साम्यम् गुणिनोत्पत्तिको गुणः गुणीनाम् ओपि अहम् सूत्रम् महताञ्चो महानहम् सूक्ष्मानाम् ओपि अहम् जीवो दुर्जयानाम् अहम् मनः हिरण्यगर्भो वेदानाम् मन्त्राणाम् प्रणवस्त्रीवित् अक्षराणाम् मकार अस्मि पदानि छन्दसामहम् इन्द्र अहम् सर्वदेवानाम् वसूनाम् अस्मि हव्वराट् आदित्यानाम् अहम् विष्णुरुद्राणाम् नीलो लोहितः ब्रह्मर्षीणाम् भृगुरहम् राजर्षीणाम् अहम् मनुः देवर्षीणाम् नरदो अहम् हविर्धान्य अस्मि धनुषु सिद्धेश्वराणाम् कपिलः सुपर्ण अहम् पतत्रिणाम् प्रजापतीनाम् दक्ष अहम् पितॄणाम् अहमर्जमा मां विद्धि उद्धवो दैत्यानाम् प्रह्लादम् असुरेश्वरम् सोमम् नक्षत्रौषधीनाम् धनेशं यक्षराक्षसाम् ऐरावतं गजेन्द्राणां जादसां वरुणं प्रभुं तपतां दुमतां सूर्यं मनुष्यानां च भूपतिं उच्चैश्रवः स्थुरज्ञानां धातूनां अस्मिकाञ्चनं यमः संयमतानां चाहं सर्पाणाम् अस्मि वासुकी नागेन्द्राणाम् अनन्त अहम् मृगेन्द्रो शृङ्गी दंशिनाम् आश्रमानमहम् तुर्यो वर्णानाम् प्रथमो अनघो तीर्थानाम् सरतसाम् गङ्गा समुद्रो सरसामहम् आयुधानम् धनुरहम् त्रिपुरग्नो धनुस्मताम् धृष्णानाम् अस्मि अहम् मेरुर्गहनानाम् हिमालयः वनस्पतीनाम् असत्त्वम् औषधीनाम् अहम् जवः पुरोद्धसाम् वसिष्ठो अहम् ब्रह्मिष्ठानाम् बृहस्पतिः स्कन्दो अहम् सर्वोश सेनान्याम् अग्रणाम् भगवानजः यज्ञानाम् ब्रह्मो यज्ञ अहम् व्रतानाम् अहम् अभिहिंसनम् वैयाग्नि अर्काम्बो वागात्मा शुचीनाम् ओपि अहम् शुचिः योगानाम् आत्मसंरोधो मन्त्रोऽस्मि विजिगीषताम् अन्वीक्षिकी कौशलानाम् विकल्पः ख्यातिवादिनाम्
स्त्रीनांतु शतो रूप अहम पुंसाम स्वयं भुवो पुम्मनः नारायणो मुनीनां च कुमारो ब्रह्मचारिणां धर्मानाम अस्मि सन्यासः खेमानाम। अब हि स्मति गुह्यानां सुनृतं मौनं मिथुनानां अजस्तु अहम् संवत्सरो अस्मि अनिमिषां ऋतूनां मधुमाधवौ मासानां मार्गशीर्षो अहम् नक्षत्राणां तथा अभिजित अहम् युगानां च कृतं धीराणां दिवलो अशीतः दैपायनो अस्मि व्यासानां कवीनां काव्योमात्मवान् वासुदेवो भगवतां तन्तु भागवतेषु अहम् किं पुरुषाणां हनुमान् विद्याधराणां सुदर्शन रत्नानां पद्मरागोऽस्मि रत्नानां पद्मरागोऽस्मि पद्मकोशो सुपेशसं रत्नानां पद्मरागोऽस्मि पद्मकोशो सुपेशसं कुशोऽस्मि दर्भो यातीनां गव्याम् आज्यां हवीषु अहम् व्यावसायिनामहं लक्षिः कितवानां छलोग्रह तितिक्षास्मि तितिक्षूनां सत्यं सत्योवतामहम् ओजोहो शहो बलवतां कर्माहं विद्धि सात्वतां सात्वतां नवो मूर्तीनाम् आदिमूर्तिरहं परा विश्वावसुः पूर्वोच्चित्तिर्गन्धर्वाप्सरसामहं भूधरानाम् अहं स्तय्यं गन्धमात्रमहं भुवः अपां रसश्च परमस्तेजिष्टानां विभावसु अपां रसश्च परम तेजिष्टानां विभावसु प्रभा सूर्येन्दु तारानां शब्द अहम् नवसुः परम् ब्रह्मणानां बलिरहम् वीराणाम् अहम् अर्जुनः भूतानां स्थितिरुत्पत्तिरहम् वै प्रतिसङ्क्रमः गोत्तुक्ति उत्सर्गो पादानम् आनन्दस्पर्शलक्षणम् आशादो अश्रोत्वघ्राणमहं सर्वेन्द्रियेन्द्रियां पृथिवी वायुरकाशो आपो योति पृथिवी वायुरकाशो आपो ज्योतिरहं महानो विकारो पुरुषो व्याप्तं रजो सत्यं तमः परम् अहम् एतत् प्रसंख्यानं ज्ञानं तत्तो विनिश्चयो महेश्वरेण जीवेन गुणेन गुणीना विना सर्वात्मनाम् ओपि सर्वेण नो भावो विद्वते क्वचित् महेश्वरेण जीवेन गुणेन गुणिना विना सर्वात्मना सर्वात्मनापि सर्वेण न भावो विद्वते क्वचित् साङ्ख्यानां परमाणूनां कालेन क्रियते मया न तथा मे विभूतीनां सृजतो अन्याने कटीशः तेयः श्रीकीर्तिरैश्वर्यो हृस्त्यागः सौभगं भगः वीर्यं तितिक्षा विज्ञानं यत्र यत्र स मे अंशकः एतास्ते कीर्तितः सर्वः संक्षेपेण विभूतयुः मनोविकारा एवैते यथा वाचाभिधीयते वाचं जच्छो मनो जच्छो प्राणानो जच्छेन्द्रियाणि च
आत्मानम आत्मना यच्छो न भूयः कल्पसे अध्वनि जो वै बांग मनसि जो वै बांग मनसि सम्यक् संयच्छन् ध्यायति तस्यो व्रतं तपोध्यानं स्रवति स्रवत्याम् अघटाम्बुद अम्बुवत् जो वै बांग मनसि सम्यक् संयच्छन् ध्यायति तस्य व्रतं तपोधानं स्रवत्याम् अघटाम्बुवत् तस्माद् मनो वचः प्राणान् निजच्छेद् मत्परायणः मद्भक्तियुक्तया बुद्ध्या ततोपरि समापते इति श्रीमद्भागवत महापुर परमहंस संहितायां वैयासिक्यां एकादश स्कंदे श्रीमद् उद्धव संवाद भगवद् उद्धव संवादे महाविभूति सरसोद्धायो समाप्तः। अथो श्रीमद्भागवत महाप्रेम परमहंस संहितायां वैयासिक्यां एकादश स्कंदे सप्तोदशोध्याय प्रारंभ श्री उद्धव उवाच जस्तयाभिहितः पूर्वं धर्मोस्तद्भक्तिलक्षणः वर्णाश्रमाचारवतां सर्वेषां दीपदामपि यथानुष्ठीयमानेन त्वयि भक्तिर्नृणां भवेत् स्वधर्मेण अरविन्दाक्षो तन्मक्षाहीतुम् अर्हसि पुराकीलो महाबाहो धर्मं परमकं प्रभो यत् तेन हंसरूपेण ब्रह्मणे अभ्याथो माधव स इदानीं सुमहता कालेनामित्रोकर्षणो न प्रायो भविता मर्तो लोके प्राग अनुशासितः वक्ता कर्ता पिता नान्य धर्मस्वाच्युतो ते भुवि सभायाम् ओपि वैरिंच्यां यत्रो मूर्तिधरः कलः कर्ता वित्रा प्रवक्ता च भवता मधुसूदन त्यक्ते महितले देवो विनष्टं क प्रवक्षति तत्त्वं न सर्वधर्मज्ञो धर्मस्त्वद्भक्तिलक्षणः यथा जसो विधि एतो तथा वर्णयो मे प्रभो श्रीसुकवाचो इत्वं स्वभृत्वो मुख्येन श्रीसुकवाचो इत्वं स्वभृत्वो मुख्येन पृष्टः स भगवान् हरिः प्रीतः क्षमाय मर्तानां धर्मानाम् आहो सनातनान् श्री भगवान् वाचो धर्म एषो तवो प्रश्नो निःश्रेयसो करो निनां वर्णाश्रमचारवतां तमुद्भवो निबोध मे आदौ कृतयुगे वर्णो नीनां हंस इति श्रुतः कृतो कृतः प्रजा जात्या तस्माद् कृतयुगं विदुः वेदः प्रणवो एवाग्रे धर्म अहं वृषोरूपधृक् उपासते तपो निष्ठा हंसं मां मुक्तो किल्विषः तितामुखे महाभागो प्राणानो मे हृदयात्रयी विद्यापादुरभूत्तस्या अहमासं त्रिविद्मखः विप्रो क्षत्रियबीटशूद्रा मुखो बाहूरूपादयः वैराजात् पुरुषात् जाता या आत्माचारुलक्षणः गृहाश्रमो जघनतो ब्रह्मचर्यं हृदो मम वक्षः स्थानाद् वने वासः संन्यासः शिरसि स्थितः
वर्णानाम वर्णाम वर्णानाम आश्रमानांच जन्म भूमि अनुसारिणी आसनो प्रकृतयो नृणाम नीचैर्नीचोत्तमोत्तमः समो दमोस्तपः शौचम् संतोषः ख्यातिरार्जवम् मद्भक्तिश्च दया सत्यम् ब्रह्म प्रकृतयोः अस्तु इमा तेजो बलम् धृतिशौर्यम् तितिक्षोक्षोदार्जमुद्यमः स्थैर्यम् ब्रह्मन्नमैश्वर्यम् खत्रो प्रकृतयोस्ति इमा आस्तिक्यम् दाननिष्ठा च अदम्भो ब्रह्म सेवनम् अतुष्टिरर्थोचोपचयैर् विश्वो विप्रशो कृतयोस्तिमा आस्तिक्यम् दाननिष्ठा च अदम्भो ब्रह्म सेवनम् अतुष्टिरर्थो उपचयैर् विप्रश कृतयोस्तिमा शुश्रूषणं द्विजगवां देवानाञ्चापि अमायया तत्रो लब्धेन संतोषः शूद्रो प्रकृतयोस्तिमा अशौचम् अनृतं स्थेयं नास्तिक्यं शुष्कविग्रह कामः क्रोधश्च तर्षश्च स्वभावो अन्त्यावसायिनां स्वभावो अन्त्यावसायिनां अहिंसा सत्यम् अस्तेयम् अकामः क्रोधो लोभता भूतप्रियो हितेहा च धर्मोऽयं सार्ववर्णिकः द्वितीयं प्राप्यानु पूर्वात् जन्म उपनयनं द्विजः वसन् गुरुकुले दान्तो ब्रह्मधीर्यतो चाहूतः द्वितीयं प्राप्यानु पूर्वात् जन्म उपनयनं द्विजः वसन् गुरुकुले दान्तो ब्रह्माधीयतो चाहूतः मेखोलाजिनो दण्ड्याक्षो ब्रह्मसूत्रो कुमण्डलोन जटिलोऽधौतद्वासो अरक्तपीठः कुशान दधत् स्नानभोजन होमेषु जपोच्चारे च वाग्यतो स्नानभोजन होमेषु जपोच्चारे च वाग्यतो न छिन्द्यात् नखरुमानि कक्षोपोस्थो गतानि अपि रेतो न अवोकीरत् रेतो न अवोकीरत् जातु ब्रह्मव्रतो धरः स्वयम् अवोकीर्णे अवोकीर्णे अवा रेतो न अवोकीरत् जातु ब्रह्मव्रतो धरः स्वयम् अवोकीर्णे अवगाह्याप्सु जतासु स्त्रीपदां जपेत् अग्नि अर्काचार्यो गो विप्रो गुरुवृद्धो असुरानो शुचिः समाहितो उपासितो स्कन्धे दे जतुवाग् जपम् आचार्य मां विजानीयात् नावमन्येत कर्हि चित् न मर्तो बुद्ध असूयेतो सर्वदेवो मयो गुरुः सायं प्रातो रूपानीयो भक्ष्यं तस्मै निवेदयेत् उच्चावचानि अन्नदोऽपि अनुज्ञातं रेतो नाभि किरेत जातु ब्रह्मो व्रतो धर स्वयं अवकीर्णे अवगाह्याप्सु जतासु स्त्रीपदं जपेत् अग्नि अर्काचार्यो गो विप्रो गुरुवृद्धो सुरान् शुचि
समाहित उपासित स्वंधिदे जतोपाग जपन आचार्य मांग बिजाने आद नावमन्नेत कर हिचित नौमर्तो बुद्ध्यासुयेत सर्वदेवो मयो गुरुः सायं प्रातो रूपानियो भक्षं तस्मै निवेदयत् जच्च अन्नद उपि अनुज्ञातम् उपोजुञ्जीतो संयतः शुश्रोषमानो आचार्यं सदोपासीतो नीचवत् जानो सज्जासनोस्थानैर्नाति दूरे कृताञ्जलिः एवं वृत्तो गुरुकुले वशेद भोगो विवर्जितः विद्या समापति यावद् बिभ्रत् ब्रोतो मखंडितम् यदि असो छंदसाम लोकमारक्षणो ब्रह्म विष्टपम् गुरवे विन्नशेद् देहम् साध्यार्थम् बृहद्व्रतम् अग्नौ गुरौ आत्मनि च सर्वभूतेषु मां परम् पृथक् धीरुपासीत ब्रह्मवर्चोऽसि अकलमसः अग्नौ गुरौ आत्मनि च सर्वभूतेषु मां परम् पृथक् धीरुपासीत ब्रह्मवर्चसि अकलमसः स्त्रीणां निरक्षणो स्पर्शो संलापो खेल्वनादिकं प्राणिनो मिथुनी भूतान अग्रिहस्तो अग्रतःस्तेजेत् शौचं माचमनं स्नानं सन्धोपास्तीर्ममार्चनं तीर्थो सेवा जपो अस्पृश्वा भक्षा संभासो वर्जनम् शौचम् आचमनम् स्नानम् सन्धोपास्तीर्ममार्चनम् तीर्थो सेवा जपो अस्पृश्वा अभक्षा संभासो वर्जनम् अगेन शौचम् आचमनम् स्नानम् सन्धोपास्तीर्ममार्चनम् तीर्थो सेवा जपो अस्पृशा भक्षा संभ्याश्वर्जनम् सर्वाश्रमं प्रयुक्तो अयम् नियमः कुलनन्दन मद्भावः सर्वभूतेषु मनो वाक्कायो संयमः एवं बृहद्व्रतो धरो ब्राह्मणो अग्निरिव जलनो मद्भक्तस्तीव्रो तपसा दग्धो कर्माशयो अमलः अथान्तरं रमावीक्षन् यथाजिता सीतागमः गुरवे दक्षिणां दत्त्वा स्नायाद् गुरवानुमोदितः गृहं वनं वपोऽभिषेत् प्रवज्येद्वाधिजोत्तमः आश्रमाद् आश्रमं गच्छेत् नान्यथा मत्परोश्चरेत् गृहार्थी सदृशीं भार्याम् उद्वहेद् अजुगुप्सितां जवीयशिंस्तु वयसा जां सवर्णानामनुक्रमात् इज्जाध्ययनो दानानि सर्वेषां च द्विजान् मनां प्रतिग्रहो अध्यापनञ्च ब्राह्मणस्यैव जाजनं प्रतिग्रहं मन्यमानः तपोस्तेजोजसोऽनुदम् अन्याभ्याम् एव जीवेतो शीलैर्वा दोषो कृतयोः ब्राह्मणस्य हि देहो अयम् क्षुद्रो कामायोनेष्वते कृच्छायो तपसे चेहं प्रेत्यान अनन्तसुखाय च
Chilo chon britva, chilo chon britva. Paritushta chitto dharmam mahantam virajam jushanah. Mayar pitatma griho evo tishtam nati prashakto samupaiti santim. Samudharanti je vipram siddhantam matparayanam. Tanu dharishe na chirad chirad apadho naurivar navat. Sarvaha samudhare duraya pitevo vyasanat prajaha. Atmanam atmana dhiro yatha gajapatir gajano. Evam vidho narapatir vimanen arkavarchasa vidhuye hashubham krishnam indrena sahomodati. Sidan vipro banik britva pannaireva padam tarit kharagena vapudakranto na sabritva kathanchano. Vaishyo britva tu rajanyo jivin mrgayaya padi charitva viprarupena na sabritva kathanchano. Shudro vrittim bhajit vaishyo Shudra karu kato kriyam krichat mukto na garhena vrittim lipseto karmana veda dhayo sadha swaha balon nadvair jatho dayam devarshi pitri bhutani mad rupani ahanyaham jajit Jadrichayopapannena suklena uparjitena ya uparjitena va dhanena prirayan bhitvano nainaiva aharet kratum Jadrichayopapannena suklena uparjitena va dhanena aprirayan bhitvano nainaiva aharet kratum Kutumbeshu na sajjeto sa pramaddeto kutam kutumbi api vipaschit na swaram pashved adrishto mopi drishtobat putro darapto bandhunam sangamaha panto sangamaha anudeham vyanti eti sapno nidra anugoyatha itvam parimrishat mukto Griheshu atithi badbasan na grihai rano badhet nirmamo nirahankrita karma bhir griho medhiyair istva rishta mamivo bhaktiman karma bhir griho medhiyair rishta mamivo bhaktiman tishted banam bopo vishet Prajavano va pari brajet. Yastu asakta matir grehe putro vitvai shanaturaha strainaha kripano dhid muro mamahumiti badhati. Aho me pitaro vridhau bharya valatmujatmuja anatha mamrite dinaha katham jivanti dukshita. Evam grihasaya khipto hrudayo muro dhirayam atripto stan anudhayan mrito andhyam vishati tamaha. Iti Srimad Bhagavati Mahaprabhu Paramahansa Sangitayam Vaya Sikshyam Ekadasa Skande Bhagavat Uddhava Sangvade Varnashrama Vibhago Namo Saptodasho Uddhayoh Samaptah. Atho Srimad Bhagavati Mahaprabhu Paramahansa Sangitayam Vaya Sikshyam Ekadasa Skande Ashtadasa Oddhayoh Prarambha Sri Bhagavan Vacho Banam Vivikshu Putresu Bharyam Nasho Sahivava Banam Vivikshu Putresu
धार्याम नश्यो सहैव सहैव वा वनो एव वशेत् शान्तः स्तृतीयं भागमायुषः कन्दोमूलफलैर्वन्नैर्मेध्वैर्वृत्तिं प्रकल्पयेत् वशितो बल्कलं वा सहस्रिणोपर्णा जिनानि वा केशो रोमो नखो सृषुर्मलानि बिभ्रियादतः न धावित अप्सु मज्जेत त्रिकालं स्तंडिलेशयः ग्रीष्मे तप्येतो पञ्चाग्निन वर्षाशु आषाढो ग्रीष्मे तप्येतो पञ्चाग्निन वर्षाशु आषाढ़ साढ़ जले आकंठ मग्नो शिशिरो एवं मृत्योस्तपोश्चरेत ग्रीष्मे तप्येतो पञ्चाग्निनो वर्षाश्वाषारुषाढ़ जले आकंठ मग्नो शिशिरो एवं मृत्योस्तपोश्चरेत अग्निपक्षं समस्नियात् अग्निपक्षं समस्नियात् कालपक्षं मथा पिबा उलुखलास्मकुट्रो वा दन्तो उलुखलो एव वा स्वयं सञ्चिनुयात् सर्वमात्मनो वृत्तिकारणं देशो कालो बलाभिज्ञो नादोदितानि अदाहृतम् स्वयं सञ्चिनुयात् सर्वमात्मनो वृत्तिकारणं देशकालो बलाभिज्ञो नाददीतानि अदाहृतम् स्वयं सञ्चिनुयात् सर्वम् आत्मनो वृत्तिकारणं देशकालो बलाभिज्ञो नाददीतानि अदाहृतं वन्नैश्चरुपुरोड्रोस्वैर्निर्वपेदकालचोदितानो न तु श्रौतेन पशुना मां जजेतो वनाश्रमी अग्निहोत्रञ्च दर्शश्च पूर्णमासश्च पूर्ववत् चतुर्मास्यानि च मुने रामनातानि च नैगमयि अग्निहोत्रञ्च दर्शश्च पूर्णमासश्च पूर्ववत् चतुर्मास्यानि च मुने रामनातानि च नैगमयि एवं चिरनेन तपसा मुनिर्धमोनिसन्ततः एवं चिरनेन तपसा मुनिर्धमोनिसन्ततः मां तपोमयम् आराध्यो ऋषिलोकाद् उपैति मां जस्तु एतत् कृच्छतः स्चिर्णं तपो निःश्रियसं महत् कामायान् अल्पियसे कामायान् अल्पियसे जुञ्जाद् बालिशो को अपरत अपरत अपरहस्ततो एवं चिरनेन तपसा मुनिर्धमने संततो मां तपोमयम् आराध्यो ऋषिलोकादुपैति मां जस्तु एतत् कृच्छतः चिरनं तपो निःश्रियसं महत् कामायाल्पीयसे जुञ्जात् बालिशो को अपरस्ततः जदासौ नियमे अल्पो जदासौ नियमे अकल्पो जदासौ जदासौ नियमे अकल्पो जरया जातो बेफतु आत्मनि अग्निन समारप्पो मच्चित्त अग्निं समाभिषत् यथा कर्म विपाकेषु लोकेषु निरयात्मसु
विराग जयति सम्यक् नस्ताग्नि प्रवज्जित ततः इष्ट्वा यथोपदेशं मां दत्त्वा सर्वस्व मृत्युजे अग्निन स्वप्राणा प्राण आवेशो निरपक्षः परिव्रजेत् विप्रश्वै संन्यासतो देवा दारादि रूपिणः विघ्नान् कुर्वन्त्यं हि अस्मान् आक्रम्य समयात् पदं बिभ्रियाच्चेत् मुनीर्वासः कोपीनाच्छादनं परं त्यक्तं न दण्डोपात्राभ्याम् अन्यत् किञ्चित् अनापदि दृष्टिपुतं न्यासेत् पादं वस्त्रपुतं पिबेत् जलं सत्त्वपुतं वदेत् वाचं मनःपुतं समाचरेत् मौनानिहानिलायाम दण्ड्याग्देहो चेतसां मौनानिहानिलायाम दण्ड्याबागो देहो चेतसां नह्येते यस्सो सन्ति अङ्गो विनुभिर्न भवेद् यतिः भिक्षां चतुर्षु वर्णेषु विगर्ह्यानो वर्जयं चरेत् भिक्षां चतुर्षु वर्णेषु विगर्ह्यानो वर्जयं चरेत् सप्तागारानो संक्लप्तां तुष्येद् लब्धेन तावता भिक्षां चतुर्षु वर्णेषु विगार्ह्यानो वर्जयंश्चरित् सप्तागारानो असंक्लप्ता संस्तुष्येद् लब्धेन तावता बहिर्जलाशयं गत्वा तत्रोपस्पृश्यवागयतुः विभज्यो पावितं शेषं भुञ्जिता शेषो माहृतम् एकश्चरेद् महिमेतां निःसङ्गः संयतीन्द्रियः आत्मोक्रीडो आत्मोरत्वात्मबानो समदर्शनो विविक्तो क्षेमशरणो मद्भावो विमलाशयुः आत्मानं चिन्तयेद् एकमभेदेन मया मुनिः अन्विक्षेतात्मनु बन्ध्यं मोक्षञ्च ज्ञाननिष्ठया बन्धो इन्द्रियो विक्षेपो मोक्षो एवाञ्च संयमः एतस्मात् नियम्य सर्ववर्गं मद्भावेन चरेत् मुनिः विरक्तः क्षुद्रो कामेभ्यो लब्धात्मनो सुखं महत् पुरग्रामो व्रजानो सार्थानो भिक्षार्थं प्रविशंश्चरेत् पुण्यो देशो सरिच्छैलो वनाश्रमो वतिं महिं बानो प्रस्थाश्रमो पदेषु अभिघ्नं भिक्षमाचरेत् संसिद्धति आश्व बानप्रस्थाश्रम पदेषु अभिघ्नं भिक्षमाचरेत् संसिद्धत्वाश्वशनमोह शुद्धसत्त्वो शिलान्धसा नैतद्वस्तुत्वया पश्येत् दृश्यमानं विनश्वति अशक्तचित्तो विरमेद् इहामत्र चिकीर्षितात् यदेतद् आत्मनि जगत् मनो वाको प्राणो संग्रहं सर्वं मायेति तर्केन स्वस्त्वत्त्वा न त्वत्स्मरेत् ज्ञाननिष्ठो विरक्तो वा मद्भक्तो वा अनभिक्षकः
सलिंगानाश्रमं त्यक्त्वा चरेत् अविधिगोचरः बुधो वा लोकवत् क्रीडेत् कुशलो जरवत् चरेत् वदेत् उन्मत्तवद् विद्वान् गोचर्यां नैगमं चरेत् वेदो वादरतो न सात् न पाषण्डी न हैतुकः शुष्को वादो विवादेन किञ्चित् पक्षं समाश्रयेत् नोद्दीजेत् जनाद्धीरो जनं चोद्दीजयेत् न तु अतिवादां तितिक्षेत नावमन्येत कञ्चन देहम् उद्दिश्य पशुवत् वैरं कुर्यात् न केनचित् एको एव परो हि आत्मा भूतेष्वात्मनि अवस्थितः जथेन्द्रुरुदपात्रेषु भूतान्येकात्मकानि च एको एव परो हि आत्मा भूतेष्वात्मनि अवस्थितः जथेन्द्रुरुदपात्रेषु भूतान्येकात्मकानि च लब्धानो विषीदेत काले काले असनं क्वचित् अलब्ध्या च विषीदेत काले काले असनं क्वचित् लब्ध्वा च हृष्येत् धृतिमानुभयं दैवतान्त्रितम् आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्यं विमिश्रते तेन तद्विज्ञायो विमुच्यते जदृच्छयोपपन्नान् अन्यं जदृच्छयोपपन्नान् अन्यम् अद्याच्छेष्टं मुतापरं तथा वासस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः शौचम् आचमनं स्नानं न तु चोदनयाचरेत् अन्यांश्च नियमानो ज्ञानी यत अहं लीलयेश्वरः न हि तस्यो विकल्प्याख्या या च मद्विक्षया हता आदेहान्त्वात् कश्चित् ख्यातिः स्ततः सम्पद्यते मया दुःखोदर्केषु कामेषु जातो निर्वेदमात्मवान् अजिज्ञासितम् अधर्मो गुरुं मुनिमुपाव्रजेत् तावद् परिचरेत् भक्तः श्रद्धावान् अनुसूयकः यावद् ब्रह्म विजानीयात् मामेव गुरुमादृतः जस्तु असंयतो सर्ववर्गः प्रचण्डेन्द्रियो सारथिः ज्ञानवैराग्यरहितो स्त्रीदण्डम् उपजीवति सुरानात्मानम् आत्मस्थं नेहन्नते माञ्च धर्मः अविपक्वकषायो अस्माद् अमुस्माच्च विहीयते भिक्षोर्धर्मः सम अहिंसा तपो इच्छा बनुकसः गृणीनो भूतो रक्षेज्जा द्विजस्वाचार्यसेवनं भिक्षोर्धर्मः सम अहिंसा तपो इच्छा बनुकसः गृहीणो भूतो रक्षेज्जा द्विजस्वाचार्यसेवनं ब्रह्मचर्यं तपः शौचं सन्तोषो भूतो सौहृदं गृहस्थस्वाप्रिणतौ गन्तुं सर्वेषां मुदुपासनम् इति मां यः स्वधर्मेण भजेत् नित्यम् अनन्यभाग् सर्वभूतेषु मद्भावो मद्भक्तिं विन्दते धीरां भक्तो उद्धवानुपायिन्या सर्वलोकमहेश्वरं सर्वोत्पत्ति
सर्वोत्पत्त्वप्यायं ब्रह्म कारणं मोपयाति सा भक्तोद्भवो बानोपायिन्या सर्वलोकमहेश्वरं सर्वोत्पत्त्वप्यायं ब्रह्म कारणं मोपयाति सा इति स्वधर्मो निर्निक्तो सत्तो निर्ज्ञातोऽहं मद्गति इति स्वधर्मो निर्निक्तो सत्तो निर्ज्ञातं मद्गति ज्ञानो विज्ञान संपन्नो न चिराद समुपैति मां वर्णाश्रमवतां धर्मो एषो आचरणो लक्षणः स एव मद्भक्ति युक्तो निःश्रेयसो करहो परः एतत्ते अविहितं साधु भवान् पृच्छति यच्च मां यथा सधर्म संयुक्तो भक्तो मां समीयात् पदं परम् इति श्रीमद्भागवत महापर्व परमहंस संहितायां वैयासिक्यां एकादशोस्कन्धे श्री भगवद उद्धव संवादे ज्योतिर्धर्म निर्णयो अष्टादशो अध्यायः समाप्तः। अथो श्रीमद्भागवत महापर्व परमहंस संहितायां वैयासिक्यां एकादशो स्कन्धे एकोनविंशो अध्यायः प्रारम्भः। श्रीभगवान् वाचो जो विद्याश्रुतो संपन्नो आत्मवानो नानुमानिकः मायामात्रमिदं ज्ञात्वा ज्ञानं च मयि संन्यसेत् ज्ञानिनोऽस्तु अहमेवेष्टो ज्ञानिनोऽस्तु अहमेवेष्टो स्वार्थो हेतुश्च सन्मतः सर्गोश्चैवापवर्गश्च नान्यो अर्थो मद्रिते प्रियः ज्ञान विज्ञान संसिद्धो पदं श्रेष्ठं विदुर मम ज्ञानी प्रियतमो अतो मे ज्ञानेन असु विभर्ति मां तपोस्तीर्थं जपो ध्यानं पवित्राणि तराणि च नालं कुर्वन्ति तां सिद्धिं जा ज्ञानो कलया कृता तस्माज् ज्ञानेन सहितं ज्ञात्वा स्वात्मनम् उद्धव ज्ञानविज्ञानसम्पन्नो भजो मां भक्तिभावतः ज्ञानविज्ञानयज्ञेन मां इष्ट्वात्मनम् आत्मनि सर्वयोग्यपतिं मां वै संसिद्धिं मुनयो अगमन् त्वयि उद्धवाश्रयति त्वयि उद्धवाश्रयति जास्त्रीविधो विकारो मयान्तरापोतति नाद्योपवर्गयोर्यत् त्वयि उद्धवाश्रयति जास्त्रीविधो विकारो मयान्तरापतति नाद्योपवर्गयोर्यत् जन्मादयो असो जदमि तवो तस्यो किं किं शूराद्दन्तयोर्जन्मादयो असो जदमि तवो तस्यो किं शूराद्यन्तयोर्जदसतो अस्ति तदेव मध्ये त्वयि उद्धवाश्रयति जस्त्रीविधो विकारो मयान्तरापतति नाद्यापो वर्गयोर्यत् जन्मादयो अशो जदमि तवो तस्यो किं शूराद्यन्तयोर्जदसतो अस्ति तदेव मध्ये। से उद्धवाचो ज्ञानं विशुद्धं विपुलं यथैतद् वैराग्यविज्ञानयुक्तं पुराणं अक्षाहि विश्वेश्वरं विश्वमूर्ते तद्भक्तियोगञ्च महद्विमिग्रं तापोत्रयेन अविहतस्यो घोरे सन्त्यप्यमानसो भवाद्धनीशो पश्यामि न अन्यच्छरणं
tavangri dandyatapatrad amrita vibarshat dashtam janam sampotitam bile asmin kalahina khudro sukho urutarsham samodharainam kripaya apo bargoir bachovhirasincho mahanubhava. Bhagavan vacho itvam etat pura raja bhismam dharma bhitambaram ajat satruho prapaccha sarvishamno anusirnatam nibritte bharate yuddhe sruhed nidhano vyuhalaha surutvya dharman bahuno pashyat mokcho dharman apricchato tano ahamte abhidhasvami devabruto mukhachrutano jnano vairagya vijnano shraddhya bhakti upagrihitano no vaikadaso pancho trino bhavan bhutesu jena vai ikshetarthaikam opi esho taj jnanam mamo nischitam etad eva hi vijnanam na tathaikena jena yat sthitto pattapayano pashyed bhavanam tigunatmakam pashyed bhavanam tigunatmanam jada adu ante cha madhye cha adu ante cha madhye cha srijyat srijyam jadin nayat jad anniyat punah statpati sankrame jachi shed etadeva sat shrutihi pratyaksham mai tihyo shrutihi pratyaksham mai tihyam manumanam chatushtvayam pramaneshu anavasthanad vikalpatsa virajyati karmanah parinamitvat avirinchadamangalam vipaschit nashvaram pashved adrishtam upi drishtavat bhakti yogah purai bhaktam priyamanayoti anagha punascha kathai swami mad bhakti karanam param saddhayamrito kathayamme shashyadamadanu kirtanam parinishthacho pujayam stuti bhistavanam mamo adaroh paricharyayam sarvangai ravivandit abhivandanam mad bhakto pujabhadhika sarvabhuteshu manmatihi madarthesu angochestacha vachasa madguneranam mayi arpanancha manasaho sarvakamo vivarjanam madarthi artho paritvago bhogasya cha sukhasya cha ishtam dattam hutam japtam madartham jadvratam tapah evam dharmair manushyanam uddhavatmo nivedidinam evam dharmair manushyanam uddhavatmo nivedinam mai anjasayayati bhaktihi ko anno artho asyavasishvati jadatmani arpitam chityam shantam sattopabrihitam dharmam jnanam sa vairagyam aisaryam chabhi paddhati jadarpitam jad vikalpe indriyai paridhavati rajasthalan chasanya nishtam jadarpitam jad vikalpe indriyai paridhavati rajasthalan chasannishtam chityam vidhi viparjayam dharmo mad bhaktikrit prapto dharmo mad bhaktikrit prakto dharmo mad bhaktikrit prakto jnanam chaikatmo darshanam guneshu asango vairagyam aisaryam cha animadayo
धर्मो मदभक्ति कृत प्रक्तो ज्ञानंचैकात्मदर्शनम गुणेषु असंगो वैराग्यम ऐश्वर्यं चानिमादयो। श्री उद्धव वाचो जमह कतिविदः प्रक्तो नियमो व्यारिकर्षणो। श्री उद्धव वाचो जमह कतिविदः प्रक्तो नियमो व्यारिकर्षणो। कः समः को दमः कृष्णो का तितिक्षा धृतिः प्रभु। किं दानं किं तपः शौर्यं किं सत्यं ऋतम् उच्यते। कस्त्यागः किं धनञ्चेष्टं को यज्ञः का च दक्षिणा। पुंसः किंश्चित् बलं श्रीमनो दयालोभश्च केशवो। का विद्या ह्रीः परा का श्रियः किं सुखं दुःखमेव च। कः पण्डितः कश्च मूर्खः कः पन्था उत्पथश्च कः। कः स्वर्गो नरकः कः सीत् को बन्धुरुत किं गृहं। क आड्यो को दरिद्रो वा कृपणः क क ईश्वर। क आड्यो को दरिद्रो वा कृपणः क क ईश्वर। एतान् प्रश्नान् मम ब्रूहि विपरीतांश्च सत्पति। श्री भगवान वाचो अहिंसा सत्यम अस्तियम मसंगो ह्री संचयो। आस्तिक्यम ब्रह्मचौर्यं च मौनम संयम क्षमाभयम्। शौचम जपोस्तपो होमो श्रद्धातिथ्यम अदर्चनम तीर्थाटनम परार्थेहा तुष्टिराचार्य सेवनम। एते यमः स नियमा उभयोर्दादशो श्रुतः। पुंसाम् उपासीतः स्तातो यथा कामं दुहन्तिः। समो मन्निष्ठता बुद्धेर्दमो इन्द्रियो संयमः। तितिक्षा दुःखो सन्मर्यो जीवो उपोस्थो ययो धृतिः। दण्डन्यासः परं ध्यानम् कामस्त्यागोस्तपः श्रितं। स्वभावविजयः शौर्यं सत्त्वञ्च समदर्शनम्। ऋतञ्च सुनृता वाणी कविभिः परिकीर्तिता। कर्मोऽसु असंयमः शौचं स्त्यागः संन्यास उच्यते। धर्म इष्टं धनं नेनां योग्यो अहं भगवत्तमः। दक्षिणा ज्ञानसन्देशः प्राणायामः परं बलम्। भगो भगो मैश्वर्यो भावो भगो भगो मैश्वर्यो भावो। लाभो मद्भक्तिरुत्तमः विद्वात्मनि भिदाबाधो। जुगुप्सा ह्रीरकर्मसु श्रीर्गुणानैरोपेक्षाद्दः। सुखं दुःखो सुखात्तयोः दुःखं कामो सुखापेक्षा। पंडितो बंधुमोक्षविद् मूर्खो देहाद्य अहं बुद्धिः। पन्थ्यामत् निगमः श्रुतः उत्पथोश्चित्तो विक्षेपः। स्वर्गः सत्तु गुणोदयः नरकः स्तमो उन्याह। बन्धुर्गुरुरहं सखे गृहं शरीरं मानुष्यं। गुणाढ्यो हि आद्य उच्यते दरिद्रो यस्तु असन्तुष्टः। कृपणो जो अजितेन्द्रियः गुणेषु अशक्तो धीरीशो गुणसंगो विपर्ययः। एतो उद्धवो ते प्रश्नः सर्वे साधु निरूपितः। किं वर्णितेन बहुना लक्षणं गुणदोषयोः। गुणो दोषो दृशिर्दोषो गुणस्तु उभयो वर्जितः। इति श्रीमद्भागवत महापुराणे परमहंस संहितायां मय्या शिक्षां एकादश स्कन्धे श्रीमद् उद्धव श्री भगवद् उद्धव संवादे श्रेयो भेद निर्णयो नाम एकोनविंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां एकादश स्कन्धे
विंशोऽध्यायः प्रारम्भः। श्री उद्धव उवाच विधिश्च प्रतिषेधश्च निगमो ह्रीश्वरस्य हि। श्री उद्धव उवाच विधिश्च प्रतिषेधश्च निगमो ह्रीश्वरस्यति अवीक्षते अरविन्दाक्ष गुणः दोषञ्च कर्मणां वर्णाश्रमो विकल्पञ्च प्रतिलोमानुलोमजं दुब्बोद्देशवयोः कालानुसर्गं नरकमेव च गुणो दोषोभिधा दृष्टिमन्तरेण वचस्तव निःश्रेयसं कथं नृणां निषेधविधिलक्षणं पितृदेवा पितृदेवं मनुष्यानां वेदश्चक्षुस्तवेश्वर श्रेयस्तु अनुपलब्धे अर्थे साध्यो साधनयोरपि गुणो दोषोभिधा दृष्टिर्निगमात्ते न हि सतः निगमेनापोवादस्य भिदाया इति ह भ्रमः। श्री भगवान वाच योगास्त्रयो मया प्रोक्ता नृणां श्रेयो विदित्सया ज्ञानं कर्मो च भक्तिश्च नोपायो अन्न अस्ति कुत्रचित् निर्विज्ञानं ज्ञानो योगो नासिनामिह कर्मसु तेषु अनिर्विन्न चित्त्यानां कर्म योगस्तु कामिनां यदृच्छया मत्कथादौ यातो सद्रस्तु जः पुमान् न निर्विन्ननातिशक्त भक्तियोग अश्व सिद्धिदः। तावत् कर्माणि कुर्वितो न निर्विद्येत यावता मत्कथा श्रवणादौ वा श्रद्धा यावत् न जायते स्वधर्मस्थो जजन् यज्ञैरनासि काम उद्धव न याति स्व स्वर्गो नरकौ यद्यन्नन्यो यदि अन्यन्यो समाचरेत् यदि अन्य स्वधर्मस्थो जजन् यज्ञैरनासि काम उद्धव न याति स्वर्गो नरकौ यदि अन्यत्न समाचरेत् अस्मिन् लोके वर्तमानः स्वधर्मस्थो अनघ शुचिः ज्ञानं विशुद्धमाप्नोति मद्भक्तिं वा यदृच्छया स्वर्गीणोऽपि एतत् मिच्छन्ति लोकं निरयीणस्तथा साधकं ज्ञानभक्तिभ्याम् उभयं तदसाधकं न नरः स्वकीर्तिं काङ्क्षेत् नारकिं वा विचक्षण नेमां लोकञ्चो काङ्क्षेत देहावेशात् प्रमादति एतद्विद्वान् पुरा मृत्योरभवायो घटेत स अप्रमत्त इदं ज्ञात्वा मर्तं ओपि अर्थो सिद्धिदं छिद्यमानं जमैरेत्वै कृतो नीडं वनस्पतिं खगः स्वकेतम् उत्सृज्य क्षेमं याति हि अलम्पटः अहोरात्रै छिद्यमानं बुद्धायोर्भयो वेपथु मुक्तसङ्गः परं बुद्ध्वा निदेहो उपोषामति निदेहमाद्यं सुलभं सुदुर्लभं प्लवं सुकल्पं गुरुकर्णधारं मयानुकूलेन नवस्वतोत्तेरितं पुमानो भवाद्यं न तरेत् स्वात्मा यदारम्भेषु निर्विन्न विरक्तः संयतीन्द्रियः नाभ्यासेत् आत्मनो योगी धारयेद् अचलं मनः धार्यमानं मनो यर्हि ब्राह्मद् अश्व नवस्थितम् धार्यमानं मनो यर्हि भ्राम्याद् आश्वानवस्थितम् अतोन्द्रितो अनुरोधेन मार्गेणात्मोवशं नयेत् मनोगतिं न विसृज्येत् जितो प्राणो जितेन्द्रियः सत्त्वसम्पन्नया बुद्ध्या
मनो आत्मो वशम नयत एष वै परमो योगो मनसो संग्रहो श्रितः हृदय ज्ञातुम अन्विच्छन् दम्म सेवार्बतो मुहु एष वै परमो योगो मनसो संग्रह श्रितः हृदय ज्ञातुम अन्विच्छन् दम्म सेवार्बतो मुहु संख्येन सर्वो भावानं प्रतिलोमानुलोमतः भवापायौ अनुधायेत मनो यावद् प्रसीदति निर्विन्नस्यो विरक्तस्यो पुरुषस्योक्तो वेदिनः मनः त्यज्यति दौरात्मं चिंतय स्वानुचिंतय जमादिभिर्जोगपथैरनिक्षिक्या च विद्या ममार्चोपासनाभिर्वा नान्यैर्जोगं स्मरेत् मनः यदि कुर्यात् प्रमादेन योगी कर्म विगर्हितं योगेनैव दहेत् अंहो नान्यत्तत्र कदाचन शेषे अधिकारे जनिष्ठा सगुणः परिकीर्तितः कर्मणां जाति अशुद्ध्यानां अनेन नियमः कृतः गुणदोषो विधानेन संज्ञानां त्याजनेच्छया जातो श्रद्धो मत्कथासु निर्विन्नः सर्वकर्मसु वेदो दुःख्यात्मकानो सर्वानो परित्यागे अपि अनीश्वरः ततो भजेत मां प्रीतः श्रद्धालुर्दृढनिश्चयो जुषमानश्च तानो कर्मानो दुःखोदरकांश्च गर्हयन् प्रक्तेन भक्तियोगेन भजतो मासकृत्मुनिः कामा हृदर्या नश्वन्ति सर्वे मयि हृदि स्थिते भिद्यते हृदय गंतिश्चिदन्ते सर्वसंशयः क्षीयन्ते चास्वकर्माणि मयि दृष्ट्यखिलात्मनि तस्माद् मद्भक्तियुक्तस्य योगिनो वै मदात्मनः न ज्ञानं न च वैराग्यं प्रायुः श्रेयो भवेदिह यत्कर्मभिर्यत्तपसा ज्ञानवैराग्यतश्च यत् योगेन दानधर्मेण श्रेयोभिरितरैरपि सर्वं मद्भक्तियोगेन मद्भक्तो लभते अञ्जसा सर्गापवर्गं मद्धाम कथञ्चित् यदि वाञ्छति न किञ्चित् साधवो धीरा भक्ता हि एकान्तिनो मम वाञ्छन्ति अपि मया दत्यं कैवल्यम् अपुनोर्भवम् नैरपेक्षं परं प्राहुर्निःश्रेयसं मनोकल्पनं नैरपेक्षं परं प्राहुर्निःश्रेयसमनोकल्पनं तस्माद् निराशीशो भक्तिर्निरपेक्षस्य मे भवेत् न मयि एकान्तभक्त्यानां गुणदोषोद्भवा गुणः साधूनां समचित्तानां बुद्धेः परमुयेयुषाम् एवम् एतान् मया दृष्टानुत्तिष्ठन्ति मे पतः क्षेमं विन्दन्ति मत्स्थानं यद्ब्रह्म परं विदुः इति श्रीमद्भागवत परमहंससंहितायां वैयासिकां एकादशस्कन्धे श्रीभगवद् उद्भवसंवादे विंशोऽध्यायो समाप्तः।